नागभयनिवारणश्रीमनसा देवी द्वादशनामस्तोत्रम् ॐ नमो मनसायै ऐ जरत्कारुर्जगद्गौरी मनसा, जरत्कारु मनसा सिद्धयोगिनी वैष्णवी नागभगिनी शैवी नागेश्वरी तथा जरत्कारुप्रियास्तिकमाता विषहरीति च महाज्ञानयुता चैव सा देवी विश्वपूजिता द्वादशैतानि नामानि पूजाकाले च यः पठेत् तस्य नागभयं नास्ति तस्य वंशोद्भवस्य च नागभीते च शयने नागग्रस्ते च मन्दिरे नागक्ष ते नागदुर्गे नागवेष्टितविग्रहे इदं स्तोत्रं पठित्वा तु मुच्यते नात्र संशयः नित्यं पठेद्यस्तं दृष्ट्वा नागवर्गः पलायते दशलक्षजपेनैव स्तोत्रसिद्धिर्भवेन्दृणाम् स्तोत्रं सिद्धिं भवेद्यस्य स विषम् भोक्तुमीश्वरः नागौघं भूषणं कृत्वा स भवेन्नागवाहनः नागासनो नागतल्पो महासिद्धो भवेन्नरः इति श्री ब्रह्मवैवर्तमःपुराणे प्रकृतिखण्डे पञ्चचत्वारिंशोऽध्याये श्रीमनसादेवी द्वादशनामस्तोत्रम्